भूतानां तस्मिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारैतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूता महाबाहो य एतं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिशूरयोः प्रणवः सर्ववेदेषु शब्दाचे पौरुषन्निषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावशो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामः बलं बलवतां चाहं कामरागविवर्जितं धर्माभिवृद्धो भूतेषु कामोऽस्मि भरतर्षभ जीव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति मामिति यत्त्वं येषु स्थितिर्गुणमयैर्भावै मेधि सर्वमिदं जगत् मोहितं नाभिजानाति मामेत्यः परमव्ययम् देवी शेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः मायया पृथग्ज्ञान आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञाने नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानियोऽप्यर्थः महं स च मम प्रिया उदाराः सर्वदेवैते ज्ञाने त्वात्मैव मे मतम् आस्तिकः स हि युक्तात्मा मामेवानुत्तमामते बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति सः ज्ञातु दुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः नियमात्मार्थाय प्रकृत्याः यो यो यायातनुः श्रद्धया चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् तथया श्रद्धया युक्तः याराधनमीयते लभते ततः कामान् मय्येव विनिधान्वितान् अन्तवत्तु फलं तेषां तद्भक्त्यल्प्यमेधशां देवानेव यतो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाप्ययमनमत्तमम् नाहं प्रकाशः सर्वस्य
यतन्ति ये साधिभूताधिदैवं मां साधियज्ञं च ये विदुः साधिभूताधिदैवं मां साधियज्ञं च ये विदुः साधिभूताधिदैवं मां साधियज्ञं च ये विदुः ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। ॐ श्रीपरमात्मने नमः। अथाष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मा किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्ता मदिदैवं किमुच्यते अभियज्ञाकसङ्कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽस्मि निरात्मनि। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो त्रिजगतः कर्मसंज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञो हवेवात्र देहे देहभृतां वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्रस्य संशयः यं यं वापि समद्भावं त्यज्यन्ते तं तमेवैति कौन्तेय सदा तत्त्वावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरनिध्य च मयि अर्पितमनो बुद्धिर्मामेवैष्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं चिद्यं याति पार्थान् चिन्तयन् कविं पुराणामनुशासितारा मनोरणीया समदुष्णुष्णवेद्यः सर्वस्य दातारमचेतरूपा मादेव्यवर्णं तमसः परस्ताभयानकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव प्रभुर्मध्ये प्राणमावेश्य सम्यक् सकं परं पुरुषमुपैति दिव्यम् वेदविदो वदन्ति विशन्ति अव्यक्तयोगीतरागाः यत्तेच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वारि संयम्य मूर्धन्यातात्मनः प्राणा मात्रितो योगधारण गोनित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजत्येहं स्यायाति परमाम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्था मामुपेत्यमु पुनर्जन्म दुःखालयमशाश्वतं नानुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाय लोकाः पुनरा
युगसहस्रान्तां हेमोरात्रविदो जनाः अव्यक्ताद्यव्यक्तः सर्वा प्रभवन्त्यः रागमे रात्रागमे प्रलीयन्ते तत्रैवाप्यर्थमुञ्जते भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमेव सर्वार्था भवहत्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यति न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यज्ञान्तस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वना विद्धि मा विद्धिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि वरदर्शव अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लवृक्षे गतिहेते जगतः शाश्वते मदे एकया यातना व्यक्ति मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु तपः सुदैव दानेषु पुण्यफलं प्रतिष्ठम् अद्येति तत्सर्वमिदं विदित्वा योगी परस्तानमुपैति चाद्यम् वेदेषु यज्ञेषु तपः सुदैव दानेषु पुण्यफलं प्रतिष्ठम् अद्येति तत्सर्वमिदं विदित्वा योगी परस्तानमुपैति चाद्यम् वेदेषु यज्ञेषु तपः सुदैव दानेषु पुण्यफलं प्रतिष्ठम् अद्येति तत्सर्वमिदं विदित्वा योगी परस्तानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योग